संचारी श्रीकृष्णाख्यं परम महा ध्यात्वा गोवर्धनसुधिस् तनुते न्यायबोधिनीम्। ओम अधिमंसं विराजमानाः परमवन्दनीयाः अस्माकं सर्वस्वभूताः महाराज श्रीचरणाः वैयाकरणकेसरिणः विद्वत्तल्लजाः महामण्डलमण्डिताः प्रमुखातिथिगुरुचरणाः तथा तत्तच्छास्त्रपारावारावगाहनकुशलाः पूज्याः आचार्यवर्याः तथा सर्वे श्रोतारश्च सर्वान् प्रणिपत्य अद्य तर्कसंग्रहस्य न्यायबोधिनी टीकान्तर्गत पूर्वपक्षव्याप्तिमादृत्य अद्य आवाभ्यां यथामति किञ्चित् प्रतिपाद्यते सम्भाविन्यस्त्रुटयः क्षन्तव्याः। आदौ साध्याभावत् अभृतित्वम् इति पूर्वपक्षव्याप्तेः स्वरूपम्। अस्य लक्ष्यः सदहेतु असदहेतुः स लक्ष्यः। यथा पर्वतो बन्यमान् धूमात् इत्यत्र साध्यं बह्निः साध्याभाव बन्यभाव तद्वान् जलहृदः तद्वृत्ति मीनादि तद्वृत्तित्वं मीनादौ अवृत्ति धूमः अवृत्तित्वं धूमे इति लक्षणसमन्वयः। तथा च धूमवान् बह्नेः इत्यत्र साध्यं धूमः तद्भावाधिकरणम् अयोगोलकं तद्वृत्तित्वम् एव बह्नौ न तु अवृत्तित्वम्। अथ असदहेतौ लक्षणागमनात् न अतिव्याप्ति तथा च साध्याभावत् अवृत्तित्वम् इति व्याप्तेः स्वरूपम्। भवद्भिः लक्षणं कृतं साध्याभावत् अवृत्तित्वं व्याप्तेः लक्षणम् इति लक्षणे कृतेपि बह्निमान् धूमात् इत्यत्रैव अव्याप्तिर्जायते। तथा हि साध्यं बह्निः साध्यभावः महानस्य वन्यभावः तद् अधिकरणं पर्वतः एवं रीत्या चालनी न्यायेन पर्वतीय वन्यभावादिकरणं महानसम् इत्यादिः ग्राह्यः। तथा च पर्वतादि निरूपिता वृत्तिता एव धूमे न तु वृत्तित्वाभावः इति सदहेतो लक्षणागमनात् अव्याप्तिः इत्यस्माकं पूर्वपक्षः। भवता उक्तं साध्याभावत् अवृत्तित्वम् इति व्याप्ते स्वरूपे स्वीकारेपि अत्र यदि साध्यभावेन महानस्य वन्यभावो गृह्यते तदा पुनः अव्याप्तिर्जायते। बन्यमान् धूमात् बह्निः साध्यमस्ति यतो हि महानस्य अपि बह्निः अस्ति तेन साध्यभावेन महानस्य वन्यभावो गृह्यते। साध्यो बन्निः साध्यः बन्निः अस्ति महानस्य बन्निः साध्यः नास्ति तदेव वन्यत्वावच्छिन्न बन्निः साध्यः अस्ति महानस्य बन्निः तु साध्यः नास्ति। तर्हि साध्याभावपदेन कथं महानस्य भावः इति वक्तुं शक्यते। अत्र साध्याभावात् अवृत्तित्वम् इति लक्षणे साध्याभावः उक्तः साध्यो बन्निः तर्हि साध्याभावः वन्यभावः कथं महानस्य वन्यभावः। महानस्य वन्यभावः अपि वन्यभावः अस्ति तेन अत्र साध्याभावेन वन्यभाव महानस्य वन्यभावो गृह्यते बन्निः एव। अत्र अत्र साध्यं बन्निः साध्याभाव साध्यो बन्निः तत्र अस्माभिः अपि तथैव श्रुतमासीत् परन्तु दाक्षिणात्यः विद्वांसः प्रायः सर्वे एव साध्यमिति वक्तव्यमिति वादं अस्मान् कथयन्ति काश्यमिति कृत्वा इत्यपि तथैव वदन्ति। अस्माभिः सर्वथा साध्य इत्येव उच्यते स्म परन्तु अधुना काश्यां प्रायः सर्वे विद्वांसः राजारामपुरप्रभृतयः सर्वेपि विद्वांसः साध्यमित्येव प्रामाणिकमिति इति वारं अस्मान् बोधयन्ति इति कृत्वा मूलं तत्र वस्तुतः साध्यशब्दः तत्र अण्यत् प्रत्ययेन निष्पद्यते अतः त्रिषु लिङ्गेषु सिद्ध्यति एव तत्र संशयः नास्ति। तथापि न्याये तथा सम्प्रदाय अस्ति इति कृत्वा तत्र केषाञ्चन विदुषां नाम गृहीत्वा ते एवं आग्रहं कुर्वन्ति साध्यमित्येव वक्तव्यम्। तर्हि विशेषणरूपेण न स्वीकुर्वन्ति साध्यं नाम पक्षः साध्यं हेतुः इति अस्ति साध्यम् इति ततः क्रियते अत्र भेदः नास्ति एवम् अस्माकं तथैव अभ्यासः अस्ति साध्यः बन्निः इति। अस्तु तर्हि साध्यं बन्निः साध्याभाव महानस्य वन्यभाव तद अधिकरणं पर्वत एव तन्निरूपिता वृत्तिता एव धूमे न तु वृत्तिता भावः। एतस्याव्याप्तेः परिहाराय अत्र लक्षणस्य परिष्कारः क्रियते।
साध्यभाव इत्यस्य साध्यनिष्ठप्रतियोगिता का भाव इत्यर्थः। तत्र साध्यनिष्ठप्रतियोगितायां साध्यतावच्छेदकव्यापकत्व इति विशेषणं दीयते, तथा च लक्षणं भवति साध्यतावच्छेदकव्यापिका या साध्यनिष्ठप्रतियोगिता तादृशप्रतियोगिता का भावाधिकरणनिरूपितवृत्तित्वाभावो व्याप्तिरिति। यत्र यत्र साध्यतावच्छेदकं तत्र तत्र प्रतियोगिता यदि स्यात् तदा साध्यतावच्छेदकस्य व्यापिका प्रतियोगिता भवति। प्रकृते तु साध्यतावच्छेदकं बह्नित्वं तस्य व्यापिका महानस्य वन्यभावीया प्रतियोगिता नास्ति। यतोहि एषा प्रतियोगिता महानस्य बह्नौ एव वर्तते, न तु सकलबह्नौ। साध्यतावच्छेदकं बह्नित्वं तु सकलबह्नौ इति कृत्वा महानस्य वन्यभावो न लक्षणघटकः। लक्षणघटकाभावः वन्यभावः, तदधिकरणं जलह्रदः, तन्निरूपिता वृत्तिता भावस्य धूमे सत्वात् अत्र अतिव्याप्तिर्न जायते। तथा च लक्षणं भवति साध्यतावच्छेदकव्यापक साध्यनिष्ठप्रतियोगिता का भावाधिकरणनिरूपितवृत्तित्वाभावो व्याप्तिरिति। श्रीमद्भिः साध्यनिष्ठप्रतियोगितायां साध्यतावच्छेदकव्यापकनिवेशेन साध्यतावच्छेदकव्यापक साध्यनिष्ठप्रतियोगिता का भावाधिकरणनिरूपितवृत्तित्वाभावो व्याप्तिरिति। एतस्मिन् लक्षणे कृतेपि वह्निघटो भयाभावमादाय वह्निमान् धूमात् इत्यत्रैव अव्याप्तिर्जायते। तथा हि अस्माभिः समवायेन वह्निघटो भयाभावः क्रियते। वह्निघटो भयाभावीया प्रतियोगिता वह्निघटो भयनिष्ठा अर्थात् वह्निनिष्ठा घटनिष्ठा च साध्यतावच्छेदकं वह्नित्वं च वह्निनिष्ठम् एवञ्च यत्र यत्र साध्यतावच्छेदकं वह्नित्वं तत्र तत्र सर्वत्र प्रतियोगिता वर्तते इति वह्निघटो भयाभावीया प्रतियोगिता साध्यतावच्छेदकव्यापिका भवति इति अयम् अभावो भवति इति घटकः। तदधिकरणं पर्वतः एकसत्त्वेपि द्वयं नास्ति इति न्यायात्। पर्वते वह्निसत्त्वेपि घटस्य असत्त्वात् तथा च वह्निघटो भयाभावादिकरणपर्वतनिरूपितवृत्तिता एव धूमे न तु वृत्तित्वाभावः इति सदहेतो लक्षणागमनात् अव्याप्तिर्जायते। तस्याः वर्णनं कथं क्रियते? विदुषा उक्तं साध्यतावच्छेदकव्यापक साध्यनिष्ठप्रतियोगिता का भावाधिकरणनिरूपितवृत्तित्वाभावो व्याप्तिरिति। एतस्य व्याप्त्या स्वरूपे स्वीकृतेपि एतस्या व्याप्त्या स्वरूपे स्वीकृतेपि अत्र पुनः साध्याभावेन यदि वह्निघटो भयाभावं गृह्यते तदा पुनः अव्याप्तिर्जायते। साध्यं वह्नि साध्याभावः वह्निघटो भयाभावः तद् अधिकरणं पर्वतः एकसत्त्वेपि द्वयं नास्ति इति न्यायात् तन्निरूपिता वृत्तिता एव धूमे न तु वृत्तित्वाभावः, तेन अत्र पुनः अव्याप्तिर्जायते इति। एतस्या व्याप्ति परिहाराय अत्र साध्यभाव इत्यस्य साध्यसामान्य रूप अर्थ स्वीक्रियते। अर्थात् साध्यतावच्छेदक धर्मेतर धर्मानवच्छिन्न साध्यतावच्छेदक धर्मावच्छिन्न साध्यनिष्ठप्रतियोगिता का भावाधिकरणनिरूपितवृत्तित्वाभावो व्याप्तिरिति। एवञ्च वह्निघटो भयाभाव न लक्षणघटकः तथा च वह्निघटो भयाभाव न लक्षणघटकः किं निमिष्टम् इदानीं किम् उक्तं? साध्यतावच्छेदकधर्मेतर धर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठप्रतियोगिता का भावाधिकरणनिरूपितवृत्तित्वाभावो व्याप्तिरिति। एवञ्च वह्निघटो भयाभाव न लक्षणघटकः तथा च वह्निघटो भयाभावीया प्रतियोगिता वह्नित्वावच्छिन्ना घटित्वावच्छिन्ना उभयत्वावच्छिन्ना च साध्यतावच्छेदकं च वह्नित्वमेव। वह्निघटो भयाभावीया प्रतियोगिता साध्यतावच्छेदकी भूतवह्नित्वावच्छिन्ना साध्यतावच्छेदकी भूतवह्नित्वेतर घटात्वाद्यवच्छिन्ना च न तु साध्यतावच्छेदकधर्मेतर धर्मानवच्छिन्ना इति कृत्वा अस्य अभावस्य लक्षणघटकत्व असम्भवात् वन्यभावमादाय लक्षणसमन्वये न कश्चन दोषः। तथा च लक्षणं भवति साध्यतावच्छेदकधर्मेतर धर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठप्रतियोगिता का भावाधिकरणनिरूपितवृत्तित्वाभावो व्याप्तिरिति। भवता लक्षणं कृतं साध्यतावच्छेदकधर्मेतर धर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठप्रतियोगिता का भावाधिकरणनिरूपितवृत्तित्वाभावो व्याप्तिरिति। एतस्मिन् लक्षणे कृते सत्यपि पुनः वह्निमान् धूमात् इत्यत्रैव अव्याप्तिर्जायते। तत्र समवायेन अस्माभिः तत्र साध्यभावपदेन अस्माभिः समवायेन वह्निभावः क्रियते, स च पर्वते वर्तते एव। तत्र संयोगेन वह्निसत्त्वेपि समवायेन तदभावः तथा च कुत्र अस्ति वह्निः? वह्निरवयवे स्व अवयवे तथा च वह्न्यभावादिकरणपर्वतनिरूपिता वृत्तिता एव धूमे न तु वृत्तित्वाभावः इति पुनः अपि अव्याप्तिर्जायते। एतस्याः निराकरणं विधीयताम्। सख्या उक्तं
साध्यतावत्सदक धर्मेतर धर्मानवच्छिन्न साध्यतावत्सदक धर्मावच्छिन्न साध्यनिष्ठ प्रतियोगिता का भावाधिकरण निरूपित प्रतित्वा भावो व्याप्तिरिति एवं लक्षणे कृते सत्यपि बह्निमान् धूमात् इत्यत्रैव अव्याप्तिर्जायते। अत्र साध्यं बह्नि साध्याभाव समवायन बन्यभाव तत्र तदधिकरणं पर्वत तत्र पर्वते संयोगेन बह्निसत्त्वेपि समवायन तदभावात् तन्निरूपिता वृत्तिता एव पुनः धूमे न तु वृत्तित्वा भावतेन अत्र अव्याप्तिर्जायते इति। एतस्याव्याप्ति परिहाराय तत्र साध्यनिष्ठ प्रतियोगितायां साध्यतावच्छेदकसम्बन्धावच्छिन्नत्व इति विश्रणं दीयते। तथा च येन सम्बन्धेन साध्यः पक्षयमतः स सम्बन्धः साध्यतावच्छेदकसम्बन्धः उच्यते। प्रकृते संयोगसम्बन्ध तत्प्रकृते संयोगसम्बन्धेन बन्नेः पर्वते अभिमततया संयोगसम्बन्धः साध्यतावच्छेदकसम्बन्धः इति। तथा च अत्र समवायन बन्हिर्नास्ति इत्यत्र प्रतियोगिता समवायसम्बन्धावच्छिन्ना साध्यतावच्छेदकी भूत संयोगसम्बन्धावच्छिन्ना प्रतियोगिता नास्ति इति समवायन बन्यभाव न लक्षणघटकः लक्षणघटका भावः संयोगेन बन्यभावः तथा च लक्षणं भवति साध्यतावच्छेदकी भूत संयोगसम्बन्धावच्छिन्न बन्नित्वावच्छिन्न बन्नित्वेतर धर्मानवच्छिन्न बन्निनिष्ठ प्रतियोगिता का भावाधिकरण जलहृद निरूपित वृत्तिता भावस्य धूमे सत्वान् अत्र व्याप्तिर्न जायते इति। समवायन बन्निर्नास्ति भावीया प्रतियोगिता समवाय संबंधावच्छिन्ना वा संयोग संबंधावच्छिन्ना। समवायन बन्निर्नास्ति एवं प्रतियोगिता समवाय संबंधावच्छिन्ना। किमर्थं संयोग संबंधावच्छिन्ना सा प्रतियोगिता किमर्थं न गीयते? तत्र समवायन बन्यभाव इत्युक्ते एवं प्रतियोगितायाः अवच्छेदकः सम्बन्धः कः भवति इत्यत्र नियमः कश्चन वर्तते वा? तस्य नियमः ज्ञायते यथा साध्यतावसम्बन्धस्य कृते नियमः उक्तः येन सम्बन्धेन साध्यः अभिमतः तथैव प्रतियोगितावसम्बन्धस्य कः सम्बन्धः प्रतियोगितावच्छेदकः भवति? येन सम्बन्धेन यन्नास्ति इति उच्यते स सम्बन्धः प्रतियोगितावच्छेदकसम्बन्धः अत्र केन सम्बन्धेन कः नास्ति इत्युक्ते समवायन बन्हिर्नास्ति इति उच्यते। अतएव समवायसम्बन्धः प्रतियोगितावसम्बन्धः। भवद्भिः साध्यनिष्ठ प्रतियोगितायां साध्यतावच्छेदकसम्बन्धत्वनिवेशेन सम्बन्धावच्छिन्नत्वनिवेशेन साध्यतावच्छेदकसम्बन्धावच्छिन्न साध्यतावच्छेदकधर्मेतर धर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठ प्रतियोगिता का भावाधिकरण निरूपित वृत्तित्व भावव्याप्तिरिति। एतस्मिन् लक्षणे कृते वृक्षः कपि संयोगी एतद् वृक्षत्वात् इत्यत्र अव्याप्तिर्जायते। कथमिति चेत् अत्र साध्यभाव इत्यनेन समवायेन कपि संयोगः नास्ति इत्यकारक प्रतिनिषिद्धभावः क्रियते। तद अधिकरणं मूलावच्छिन्नो वृक्षः तद् वृत्तित्वम् एव एतद् वृक्षत्वे न तु तद् अवृत्तित्वम् इति सद्हेतौ लक्षणागमनाद् अव्याप्तिर्जायते। एतस्याः निराकरणं विधीयताम्। सख्या उक्तं साध्यतावच्छेदकसम्बन्धावच्छिन्न साध्यतावच्छेदकधर्मेतर धर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठ प्रतियोगिता का भावाधिकरण निरूपित वृत्तित्वा भावो व्याप्तिरिति। एवं लक्षणे स्वीकृतेपि अत्र पुनः वृक्षः कपि संयोगे एतद् वृक्षत्वात् इत्यत्रैव अव्याप्तिर्जायते। अत्र साध्यं कपि संयोगः साध्याभावः कपि संयोगाभावः तद् अधिकरणं मूलावच्छिन्नो वृक्षः तत्र शाखावच्छेदेन कपि संयोगसत्त्वेपि मूलावच्छेदेन तदभावात् तन्निरूपिता वृत्तिता एव एतद् वृक्षत्वे न तु वृत्तित्वा भावः इति। एतस्याव्याप्तेः परिहाराय अत्र साध्याभावे प्रतियोगी व्यधिकरणत्व इति विश्रणं दीयते। प्रतियोगी व्यधिकरणत्वञ्च प्रतियोग्यधिकरणावृत्तित्वम् इति। अत्र साध्याभावपदेन तादृशभावो ग्राह्य य प्रतियोग्यधिकरणावृत्तिः स्यात्। प्रकृते तु साध्याभावः कपि संयोगाभावः स च सर्वत्र वर्तते। अत्र बोधाय अस्माभिः उच्यते कपि संयोगाभावः वृक्षेपि वर्तते गुणादिषु अपि वर्तते। तत्र वृक्षवृत्ति कपि संयोगाभावः प्रतियोग्यधिकरणवृत्तिः कपि संयोगाभावस्य प्रतियोगी कपि संयोगः तद् अधिकरणं वृक्षः तद्वृत्ति कपि संयोगाभावः। अतः साध्यभावपदेन वृक्षवृत्ति कपि संयोगाभावः ग्रहीतुं न शक्यते अपितु गुणवृत्ति कपि संयोगाभावः गृह्यते। वृक्षवृत्ति कपि संयोगाभावः ग्रहीतुं न शक्यते। गुणवृत्ति कपि संयोगाभावः अत्र ग्रहीतुं शक्यते वा? शक्यते। तर्हि कथं लक्षणसमन्वयः? सत्यं साध्यभावः ग्राह्यः खलु पूर्वपक्षे लक्षणम् अस्ति
वदतु वदतु या अग्रे वदतु समन्वयं करोतु तत्र गुणवृत्तिकविसमयाभावस्तु न प्रत्योग्यधिकरणवृत्तिः वृत्तिः प्रतियोगी कविसंयोगः तदधिकरणं वृक्षः तत्र वृक्षवृत्तिकविसंयोगभावः नास्ति तत्र गुणवृत्तिकवि किमर्थं तत्र वृक्षे गुणवृत्तिकविसंयोगाभावः न तिष्ठति तिष्ठति क्षम्यतां तत्र वृक्षवृत्तिकविसंयोगभावः सत्त्वेपि गुणवृत्तिकविसंयोगभावः नास्ति किमर्थं तत्र वृक्षे उभौ अपि कविसंयोगाभावौ एकः एव तत्र कविसंयोगाभावे भावे भेदः वर्तते किं तयोः कविसंयोगाभावयोः भेदः वर्तते वर्तते एव तत्र अत्र अत्र तस्य प्रश्नस्य समाधानं न भवति व्याख्यानेन साध्यस्य अनधिकरणम् इति व्याख्यानं करणीयं यथा सिद्धान्तलक्षणे क्रियते अत्र यदि तथा कर्तुं न शक्नुमः अधिकरणभेदेन अभावभेदात् इति अधिकरणभेदेन अभावभेदात् एवम् इदानीं तथा स्वस्य कविसंयोगभावस्य प्रतियोगिनः कविसंयोगस्य अधिकरणे वृक्षे अवर्तमानो अभावः गुणवृत्तिकविसंयोगाभावः तद् अधिकरणं गुणः तन्निरूपिता वृत्तिता गुणत्वे पश्यतु किं वक्तव्यं कविसंयोगाभावस्य अधिकरणं वृक्षः गृहीतः अत एव तन्निरूपितवृत्तिता एतद्वृक्षत्वे इति दोषः इदानीं किम् उच्यते अभावः प्रतियोगिव्यधिकरणः ग्राह्यः अर्थात् प्रतियोग्यधिकरणा वृत्तिः ग्राह्यः तर्हि इदानीं कविसंयोगाभावस्य अधिकरणं गुणः गृह्यते यदा गुणः गृह्यते तत्र कविसंयोगाभावस्य अधिकरणं गुणः तर्हि प्रतियोगिनः अनधिकरणं गुणः अस्ति अतः सः अभावः प्रतियोगिव्यधिकरणो जातः एवं रीत्या अग्रे गन्तव्यं परन्तु प्रश्नस्तु यतः आचार्यः प्रश्नं कृतः सः तु अस्ति एव इदानीमपि एवं तथा च तत्र गुणे अवर्तमानो अभावः गुणवृत्तिकविसंयोगाभावः तदधिकरणं गुणः तन्निर्भिता वृत्ता गुणत्वे वृत्ताभावः एतद्वृक्षत्वे तथा लक्षणसमन्वयः तथा च लक्षणं भवति साध्यतावच्छेदकसम्बन्धावच्छिन्न साध्यतावच्छेदकधर्मेतरधर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठ प्रतियोगिताक प्रतियोग्यधिकरणावृत्त्यभावाधिकरणनिरूपितवृत्ताभावो व्याप्तिरिति भवद्भिः लक्षणं कृतं साध्यतावच्छेदकसम्बन्धावच्छिन्न साध्यतावच्छेदकधर्मेतरधर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठप्रतियोगिताक प्रतियोग्यधिकरणवृत्त्यभावाधिकरणनिरूपितवृत्तिभावो व्याप्तिरिति एतस्मिन् लक्षणे कृतेपि पुनः द्रव्यं गुणकर्मण्यत्व विशिष्टसत्तावत् द्रव्यत्वात् इत्यत्र अव्याप्तिर्जायते तथा हि द्रव्यं पक्ष्यः गुणकर्मण्यत्व विशिष्टसत्ता साध्यं द्रव्यत्वं हेतुः प्रकृते साध्याभावः गुणकर्मण्यत्व विशिष्टसत्ताभावः सप्रतियोगी विधिगणो नास्ति अयं सदेतु असिदेतु वा सदेतु कथं यत्र यत्र द्रव्यत्वं तत्र तत्र गुणकर्मण्यत्व विशिष्टसत्ता कथं सत्ता तु द्रव्यगुणकर्मस्य त्रिषु भवति गुणकर्मण्यत्व विशिष्टसत्ता सत्ता च द्रव्यगुणकर्मसु तिष्ठति गुणकर्मान्यत्व विशिष्टसत्ता कुत्र तिष्ठति द्रव्ये कथं कथं ज्ञायते गुणकर्म अन्यतम अन्य अन्यत् गुणकर्मान्ये अन्यत् गुणकर्म सत्ता च द्रव्यगुणकर्मसु तिष्ठति गुणकर्म आयाति चेत् द्रव्य गुणकर्म भिन्नत्व विशिष्ट भिन्नत्वविशिष्टस्य गुणकर्म भिन्नत्व विशिष्टा सत्ता यत्र गुणकर्म भिन्नत्वम् अस्ति सत्ता च अस्ति तथा द्रव्यं भवति द्रव्यं भवति क्षमतां गुरवः प्रतियोगी विधिगणत्वं नाम प्रतियोग्यधिकरण अवृत्तित्वम् अत्र गुणकर्मण्यत्व विशिष्टसत्ताभावस्य प्रतियोगिनी गुणकर्मण्यत्व विशिष्टसत्ता एवमेव शुद्धसत्तापि प्रतियोगिनी विशिष्टं शुद्धं नातिरिच्यते इति न्यायात् एवञ्च प्रतियोगिनः शुद्धसत्तायाः अधिकरणे गुणे वर्तमानो भावः गुणकर्मण्यत्व विशिष्टसत्ताभावः न तु अवर्तमानो भावः तथा च साध्यभावस्य प्रतियोगी विधिगणत्वाभावात् पुनः अपि अव्याप्तिर्जायते एतत् समाधीयताम् श्रीमद्भियुक्तं साध्यतावच्छेदकसम्बन्धावच्छिन्न साध्यतावच्छेदकधर्मेतरधर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठ प्रतियोगिताक प्रत्योग्यधिकरणावृत्त्यभावाधिकरणनिरूपितवृत्तित्वाभावो व्याप्तिरिति इत्युक्तेपि अत्र पुनः द्रव्यं गुणकर्माण्यत्वविशिष्टतावत् द्रव्यत्वात् इत्यत्रैव अव्याप्तिर्जायते अत्र साध्यं गुणकर्माण्यत्वविशिष्टता साध्याभाव विशिष्टताभावः तस्य प्रतियोगिनी विशिष्टता एवमेव शुद्धसत्ता अपि विशिष्टं शुद्धान्नातिरिच्यते इति न्यायात् शुद्धसत्तायाः अधिकरणे गुणे विशिष्टताभावस्य सत्त्वात् अत्र प्रतियोगी व्यधिकरणत्व अभावात् अत्र व्याप्तिर्जायते
एतस्याव्याप्ते परिहाराय अत्र प्रथमं तावत् ओम ओम विशिष्टसत्ताभावः प्रतियोगिसमानाधिकरणं कथं जातः? विशिष्टसत्ताभावः विशिष्टं शुद्धानातिरिच्यते। सत्तायाः अधिकरणं गुणः। तत्र यदि विशिष्टसत्ताभावस्य अधिकरणम् अस्माभिः गृह्यते सामान्यं। सत्ता सामान्य न तिष्ठति, अत एव अभावः गृह्यते। सत्ताभावस्य अधिकरणं सामान्यं, तन्निरूपित वृत्तिता सामान्यत्वे वृत्तित्वा लक्षणसमन्वयः भवति, अव्याप्तिः नास्ति। अस्य हेतुः ग्राह्यः। अत्र अतिव्याप्तिः दोषः दातव्यः, अत्र अव्याप्तिर्नैव भवति। वादी भद्रं न पश्यति, अतः विशिष्टसत्तायाः सत्ताभावस्य अधिकरणं तत्र गुणः गृह्यते। अस्तु गुरवः उक्तं। तथा च अस्तु परिष्कारं करोतु। एतस्याव्याप्तेः परिहाराय अत्र प्रथमं तावत् प्रतियोग्यधिकरण इत्यस्य प्रतियोगिनिष्ठा देयता निरूपिताधिकरणतावत् इत्यर्थः। तत्र प्रतियोगिनिष्ठा अधेयतायां प्रतियोगितावच्छेदकावच्छिन्नत्व इति विशेषणं दीयते। तथा च अत्र गुणकर्माण्यत्वविशेषता भावस्य प्रतियोगिनी विशेषता प्रतियोगितावच्छेदकं गुणकर्माण्यत्वविशेषतात्वं तदवृत्त्यभावः। अत्र च गुणकर्माण्यत्वविशेषतात्वावच्छिन्न देयता निरूपिताधिकरणतावत् द्रव्यं तदवृत्त्यभावः गुणकर्माण्यत्वविशेषताभावः तदधिकरणं गुणः तन्निरूपिता वृत्तिता गुणत्वे वृत्तिताभावः द्रव्यत्वे तथा लक्षणसमन्वयः। तथा च लक्षणं भवति साध्यतावच्छेदकसम्बन्धावच्छिन्न साध्यतावच्छेदकधर्मेतरधर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठप्रतियोगितावच्छेदकधर्मावच्छिन्न प्रतियोग्यधिकरणावृत्त्यभावाधिकरणनिरूपितवृत्ताभावो व्याप्तिरिति। भवता लक्षणं कृतं साध्यतावच्छेदकसम्बन्धावच्छिन्न साध्यतावच्छेदकधर्मेतरधर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठप्रतियोगितावच्छेदकावच्छिन्न प्रतियोग्यधिकरणवृत्त्यभावाधिकरणनिरूपितवृत्तितभावो व्याप्तिरिति। एतस्मिन् लक्षणे कृते सत्यपि पुनः वह्निमान् धूमात् इत्यत्रैव अव्याप्तिर्जायते। तथा हि वन्यभावः प्रतियोगी विधिकरणः न भवति। तत्र संयोगेन वन्यभावस्य अतिव्याप्तिर्दातव्या, वस्तुतः अव्याप्तिर्नैव भवति। व्यभिचारे उदाहरणं ग्राह्यं। तत्र संयोगेन वन्यभावस्य अधिकरणं जल्लदः, तत्रापि कालिकसम्बन्धेन वह्निरस्तेव। तथा च वन्यभावः प्रतियोगितावच्छेदकावच्छिन्न प्रतियोग्यधिकरणवृत्तिरेव इति प्रतियोगी व्यधिकरणसाध्यभावो न भवति इति सद्हेतुकस्थले सद्हेतौ लक्षणागमनात् अव्याप्तिर्जायते। एतस्याः वारणं विधीयताम्। भवद्भिः उक्तं साध्यतावच्छेदकसम्बन्धावच्छिन्न साध्यतावच्छेदकधर्मेतरधर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठप्रतियोगितावच्छेदकधर्मावच्छिन्न प्रतियोग्यधिकरणावृत्त्यभावाधिकरणनिरूपितवृत्ताभावो व्याप्तिरिति। एवं लक्षणे कृते सत्यपि अत्र पुनः वह्निमान् धूमात् इत्यत्रैव अव्याप्तिर्जायते। अत्र साध्यभावः प्रतियोगी व्यधिकरणो नास्ति। साध्यभावाधिकरणे जलहृदे कालिकसम्बन्धेन वह्नेः सत्त्वात् प्रतियोगी व्यधिकरण अभावात् अत्र पुनः अव्याप्तिर्जायते। तस्याव्याप्ति परिहाराय तत्र प्रतियोगिनिष्ठा अधेयतायां प्रतियोगितावच्छेदकसम्बन्धावच्छिन्नत्व इति विशेषणं दीयते। तथा च अत्र प्रकृते संयोगसम्बन्धेन प्रतियोगितावच्छेदकसम्बन्धः संयोगसम्बन्धेन वन्यभावाधिकरणे संयोगेन वह्नेः असत्त्वात् अत्र व्याप्तिर्न जायते। तथा च लक्षणं भवति साध्यतावच्छेदकसम्बन्धावच्छिन्न साध्यतावच्छेदकधर्मेतरधर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठप्रतियोगितावच्छेदकसम्बन्धावच्छिन्न प्रतियोगितावच्छेदकधर्मेतरधर्मानवच्छिन्न प्रतियोगितावच्छेदकधर्मावच्छिन्न प्रतियोगिनिष्ठा देयता निरूपिताधिकरणताश्रयवृत्त्यभावाधिकरणनिरूपितवृत्ताभावो व्याप्तिरिति। भवता लक्षणं कृतं साध्यतावच्छेदकसम्बन्धावच्छिन्न साध्यतावच्छेदकधर्मेतरधर्मानवच्छिन्न साध्यतावच्छेदकधर्मावच्छिन्न साध्यनिष्ठप्रतियोगितावच्छेदकसम्बन्धावच्छिन्न प्रतियोगितावच्छेदकधर्मेतरधर्मानवच्छिन्न प्रतियोगितावच्छेदकधर्मावच्छिन्न प्रतियोगी निष्ठा ध्येयता निरूपिताधिकरणताश्रयावृत्त्यभावाधिकरणनिरूपितवृत्तितभावो व्याप्तिरिति। एतस्मिन् लक्षणे कृतेपि धूमान् वह्नेः इत्यत्र अतिव्याप्तिर्जायते। कथमिति चेत् धूमाभावादिकरणं यथा अयगोलकं तथा जलरथोऽपि वर्तते। जलरथे वह्निश्च अवृत्तिः अवृत्तित्वं वह्नौ इति असद्हेतौ
लक्षणगमनाद् अतिव्याप्तिर्जायते। वारयतु। श्रीमद्भिः उक्तं साध्यतावच्छेदक संबंधावच्छिन्न साध्यतावच्छेदक धर्मेतर धर्मानवच्छिन्न साध्यतावच्छेदक धर्मावच्छिन्न साध्यनिष्ठ प्रतियोगिताक प्रतियोगितावच्छेदक संबंधावच्छिन्न प्रतियोगितावच्छेदक धर्मेतर धर्मानवच्छिन्न प्रतियोगितावच्छेदक धर्मावच्छिन्न प्रतियोगी निष्ठा देयता निरूपिता अधिकरणताश्रयवृत्त्य भावाधिकरण निरूपित वृत्त्वा भावो व्याप्तिरिति। एवं लक्षणीकृते सत्यपि अत्र पुनः धूमवान् बन्नेः इत्यत्रैव अतिव्याप्तिर्जायते। अत्र धूमा भावाधिकरणं यथा अयोगलकं तथैव जलहृदोऽपि तत्र जलहृदे बह्नेः असत्वात् तत्र असधेतौ लक्षणगमनात् अत्र अतिव्याप्तिर्जायते। अतिव्याप्तेः परिहाराय अत्र लक्षणस्य परिष्कारः क्रियते। प्रथमं तावत् वृत्त्वाभाव इत्यस्य वृत्तित्वनिष्ठ प्रतियोगिता निरूपकाभाव इत्यर्थः। तत्र वृत्तित्वनिष्ठ प्रतियोगितायां वृत्तात्व व्यापकत्व विश्रणं दीयते। तथा च संक्षेपतः साध्याभावाधिकरण निरूपित वृत्तात्व व्यापक वृत्तित्वनिष्ठ प्रतियोगिता भावो व्याप्तिरिति। अत्र धूमाभावाधिकरण अयोगलक निरूपित वृत्तिता एका धूमाभावाधिकरण जलहृदय निरूपित वृत्तिता द्वितीया। एवं उभयोः वृत्तितयोः वृत्तात्वम् अस्ति परन्तु प्रतियोगिता तु धूमाभावाधिकरण जलहृदय निरूपित वृत्तायाम् एव न तु धूमाभावाधिकरण अयोगलक निरूपित वृत्तायाम्। एवञ्च धूमाभावाधिकरणे जलहृदये निरूपिता धूमाभावाधिकरणे जलहृदये विवक्षिता धूमाभावाधिकरण जलहृदय निरूपित वृत्तिता निष्ठा प्रतियोगिता वृत्तात्वस्य व्यापिका प्रतियोगिता नास्ति। एवञ्च धूमाभावाधिकरण अयोगलक निरूपित वृत्तायामेव बन्नौ सत्त्वात् तत्र अतिव्याप्तिर्न जायते। पुनः कीदृशः विवक्षितः वृत्तितात्व व्यापक धूमाभावाधिकरण जलहृदय निरूपित वृत्ता नास्ति अत्र कोऽपि अभावलक्षणघटकः नास्ति असदेतु अस्ति असदेतु आम् आम् भवद्भिः संक्षेपतः साध्याभावाधिकरण वृत्तात्व व्यापक वृत्तित्व निष्ठ प्रतियोगिता का भावो व्याप्तिरिति इति रीत्या परिष्कारो विहितः। इति लक्षणे परिष्कृतेपि वृत्तित्व घटो भयाभावमादाय वह्नि हेतु अतिव्याप्तिर्जायते। तदा हि वह्निः अतिव्याप्तिर वृत्तित्व घटो भयाभावमादाय वृत्तित्व घटो उदाहरण तो वृत्तित्व घटो भयाभावमादाय वह्नि हेतु अतिव्याप्तिर्जायते। तथा हि वह्निः अयोगलक निरूपित वृत्तिताश्रय इति वृत्तितायाः वह्नौ सत्त्वेपि वृत्तित्व घटो भयं वह्नौ नास्ति। अतः वृत्तित्व घटो भयाभावस्य वह्नौ सत्त्वात् अतिव्याप्तिर्जायते। भवति हि वृत्तित्व घटो भयाभावीया प्रतियोगिता वृत्तितात्वात् व्यापिकेति। अस्याः वर्णनं कथं क्रियते? भवता उक्तं साध्याभावाधिकरण निरूपित वृत्तात्व व्यापक वृत्तित्वनिष्ठ प्रतियोगिता का भावो व्याप्तिरिति। एवं लक्षणे कृतिभिः अत्र पुनः वृत्तित्व घटो भयभावादाय अत्र पुनः अतिव्याप्तिर्जायते। साध्याभावाधिकरण अयोगलोक निरूपित वृत्तायाः बह्नौ सत्त्वेपि घटत्वस्य असत्त्वात् अत्र बह्निघटो वृत्तित्व घटो भयाभावः बह्नौ सत्त्वात् अत्र अतिव्याप्तिर्जायते। तस्य अतिव्याप्तेः परिहाराय वृत्तित्वनिष्ठ प्रतियोगितायां वृत्तात्वेतर धर्मानवच्छिन्नत्व इति विश्रणं दीयते। तथा च लक्षणं भवति साध्याभावाधिकरण निरूपित वृत्तात्वेतर धर्मानवच्छिन्न वृत्तात्वावच्छिन्न वृत्तित्वनिष्ठ प्रतियोगिता का भावो व्याप्तिरिति। अत्र प्रकृते वृत्तात्वेतर घटत्ववयत्वावच्छिन्नत्वात् न अतिव्याप्तिर्जायते। मित्रैः वृत्तित्वनिष्ठ प्रतियोगितायां वृत्तित्वेतर धर्मानवच्छिन्नत्व निवेशेन
साध्यतावचक संबंध अवच्छिन्न साध्यतावचक धर्मेतर धर्मानवच्छिन्न साध्यतावचक धर्मावच्छिन्न साध्यनिष्ठ प्रतियोगितावचक संबंध अवच्छिन्न प्रतियोगितात्वेतर धर्मानवच्छिन्न प्रतियोगितावचक धर्मावच्छिन्न प्रतियोगी निष्ठा ध्येयता निरूपिता धिगणता श्रया वृत्त्य भावाधिकरण निरूपित वृत्तितात्वेतर धर्मानवच्छिन्न वृत्तितत्वावच्छिन्न वृत्तित्वनिष्ठ प्रतियोगिता का भावो व्याप्तिरिति एतस्मिन् लक्षणे कृतेपि पर्वतो वह्निमान् धूमात् इति प्रसिद्ध सद्हेतौ अव्याप्तिर्जायते कथमिति चेत् वह्न्यभावादिकरणं धूमावयवः तन्निरूपिता समवायसम्बन्धावच्छिन्ना वृत्तिता एव धूमे इति अव्याप्तिर्जायते एतत् समाधीयताम्। श्रीमद्भिः साध्याभावाधिकरण निरूपित वृत्तात्वेतर धर्मानवच्छिन्न वृत्तात्वावच्छिन्न वृत्तित्वनिष्ठ प्रतियोगिता का भावो व्याप्तिरिति एवं लक्षणे स्वीकृतेपि अत्र बह्निमान् धूमात् इत्यत्रैव व्याप्तिर्जायते। साध्यं बह्नि साध्याभावः बन्यभावः तदधिकरणं धूमावयवः तन्निरूपिता समवायसम्बन्धा वृत्तिता धूमे न तु वृत्तिताभाव तेन अत्र पुनः अव्याप्तिर्जायते। तस्य अव्याप्तेः परिहाराय तत्र वृत्तित्वनिष्ठ प्रतियोगितायां हेतुतावच्छेदकसम्बन्धावच्छिन्नत्वं निवेश्यते। तथा च लक्षणं भवति साध्यतावच्छेदक संबंधावच्छिन्न साध्यतावच्छेदक धर्मेतर धर्मानवच्छिन्न साध्यतावच्छेदक धर्मावच्छिन्न साध्यनिष्ठ प्रतियोगितावच्छेदक संबंधावच्छिन्न प्रतियोगितावच्छेदक धर्मेतर धर्मानवच्छिन्न प्रतियोगितावच्छेदक धर्मावच्छिन्न प्रतियोगी निष्ठा ध्येयता निरूपिता धिगणता श्रया वृत्त्य भावाधिकरण निरूपित हेतुतावच्छेदक संबंधावच्छिन्न वृत्तितात्वेतर धर्मानवच्छिन्न वृत्तितात्वावच्छिन्न वृत्तित्वनिष्ठ प्रतियोगिता का भावो व्याप्तिरिति। ओम धन्यवादः।